ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। स इत्थं द्विजमुख्येन सह सङ्कथयन् हरिः सर्वभूतमनोभिज्ञस्मयमान उवाच तम्। ब्रह्मण्यो ब्राह्मणं कृष्णो भगवान् प्रहसन् प्रियं प्रेम्णा निरीक्षणेनैव प्रेक्षन् खलु सतां गतिः। श्रीभगवानुवाच। किमुपायनमानीतं ब्रह्मन्मे भवता गृहात् अण्वप्युपाहृतं भक्तैः प्रेम्णा भूर्येव मे भवेत्। भूर्यप्यभक्तोपहृतं न मे तोषाय कल्पते। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः। इत्युक्तोऽपि द्विजस्तस्मै व्रीडितः पतये श्रियः पृथुकप्रसृतिं राजन्न प्रायच्छदवाङ्मुखः। सर्वभूतात्मदृक्साक्षात् तस्यागमनकारणं विज्ञायाचिन्तयन्नायं श्रीकामो मा भजत्पुरा। पत्न्याः पतिव्रतायास्तु सखा प्रियचिकीर्षया प्राप्तो मामस्य दास्यामि सम्पदो मर्त्यदुर्लभाः। इत्थं विचिन्त्य वसनाच्चीरबद्धान् द्विजन्मनः स्वयं जहार किमिदमिति पृथुकतण्डुलान्। नन्वेतदुपनीतं मे परमप्रीणनं सखे तर्पयन्त्यङ्गमां विश्वमेते पृथुकतण्डुलाः। इति मुष्टिं सकृज्जग्ध्वा द्वितीयां जग्धुमाददे तावच्छ्रीर्जगृहे हस्तं तत्परा परमेष्ठिनः। एतावतालं विश्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोकेऽथवामुष्मिन् पुंसस्त्वत्तोषकारणम्। ब्राह्मणस्तान्तु रजनीमुषित्वाच्युतमन्दिरे भुक्त्वा पीत्वा सुखं मेने आत्मानं स्वर्गतं यथा। स्वभूते विश्वभावेन स्वसुखेनाभिवन्दितः जगामस्वालयन्तातपथ्यनुव्रज्यनन्दितः। स चालब्ध्वा धनं कृष्णान्न तु याचितवान् स्वयं स्वगृहान् व्रीडितो गच्छन् महद्दर्शननिर्वृतः। अहो ब्रह्मण्यदेवस्य दृष्टा ब्रह्मण्यतामया यद्दरिद्रतमो लक्ष्मीमाश्लिष्टो बिभ्रतोरसि। वाहन् दरिद्रः पापीयान् क्व कृष्णश्रीनिकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरम्भितः। निवासितः प्रियाजुष्टे पर्यङ्के भ्रातरो यथा महिष्या बीजितश्रान्तो बालव्यजनहस्तया। शुश्रूषया परमया पादसंवाहनादिभिः पूजितो देवदेवेन विप्रदेवेन देववत्। स्वर्गापवर्गयोः पुंसां रसायां भुवि सम्पदां सर्वासामपि सिद्धीनां मूलं तच्चरणार्चनम्। अधनो जन्धनं प्राप्य माद्यन्नुच्चैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे भूरिना ददात्। इति तच्चिन्तयन्नन्तः प्राप्तो निजगृहान्तिकं सूर्यानलेन्दुसङ्काशैर्विमानैः सर्वतो वृतम्। विचित्रोपवनोद्यानैः कूजद्विजकुलाकुलैः प्रोत्फुल्लकुमुदाम्भोजकल्हारोत्पलवारिभिः जुष्टं स्वलङ्कृतैः पुंभिः स्त्रीभिश्च हरिणाक्षिभिः। किमिदं कस्य वा स्थानं कथं तदिदमित्यभूत्। एवं मीमां समानन्तन्नरानार्योऽमरप्रभाः प्रत्यगृह्णन् महाभागं गीतवाद्येन भूयसा। पतिमागतमाकर्ण्य पत्न्युद्धर्षाति सम्भ्रमा निश्चक्रामगृहात्तूर्णं रूपिणी श्रीरिवालयात्। पतिव्रता पतिं दृष्ट्वा प्रेमोत्कण्ठाश्रुलोचना मीलिताक्षणमद्बुद्ध्या मनसा परिषस्वजे। पत्नीं वीक्ष्य विस्फुरन्तेन् देवीं वैमानिकीमिव। दासीनां निष्ककण्ठीनां मध्ये भान्तीं स विस्मितः। प्रीतस्वयन्तया युक्तः प्रविष्टो निजमन्दिरम्। मणिस्तम्भशतोपेतं महेन्द्रभवनं यथा। पयःफेनदिभाशय्यादान्ता रुक्मपरिच्छदाः। पर्यङ्का हेमदण्डानि चामरव्यजनानि च। आसनानि च हैमानि मृदूपस्तरणानि च। मुक्तादामविलम्बीनि वितानानि द्युमन्ति च। स्वच्छस्फटिककुड्येषु महामारकतेषु च। रत्नदीपाभ्राजमानाललना रत्नसंयुताः। विलोक्य ब्राह्मणस्तत्र समृद्धेः सर्वसम्पदा। तर्कयामास निर्व्यग्रस्वसमृद्धिमहैतुकीम्। नूनं बतैतन्मम दुर्भगस्य शश्वद्दरिद्रस्य समृद्धिहेतुः। महाविभूतेरवलोकतोऽन्यो नैवोपपद्येत यदूत्तमस्य। नन्वब्रुवाणो दिशते समक्षं याचिष्णवे भूर्यपि भूरिभोजः। पर्जन्यवत्तत्स्वजमेक्षमाणो दाशार्हकाणामृषभः सखा मे। किञ्चित्करोत्युर्वपि यत्स्वदत्तं सुहृत्कृतं फल्ग्वपि भूरिकारी। मयोपनीतां पृथुकैकमुष्टिं प्रत्यग्रहेत्प्रीतियुतो महात्मा। तस्यैव मे सौहृदसख्यमैत्री दास्यं पुनर्जन्मनि जन्मनि स्यात्। महानुभावेन गुणालयेन विसज्जतस्तत्पुरुषप्रसङ्गः। भक्ताय चित्रा भगवान् हि सम्पदो राज्यं विभूतेर्न समर्थयत्यजः। अदीर्घबोधाय विचक्षणः स्वयं पश्यन्निपातं धनिनां मदोद्भवम्। इत्थं व्यवसितो बुद्ध्या भक्तोऽतीव जनार्दने। विषयाञ्जाययात्यक्ष्यन् बुभुजे नातिलम्पटः। तस्य वै देवदेवस्य हरेर्यज्ञपतेः प्रभोः। ब्राह्मणाः प्रभवो दैवन्नतेभ्यो विद्यते परम्। एवं स विप्रो भगवत्सुहृत्तदा दृष्ट्वा स्वभृत्यैरजितं पराजितम्। तद्ध्यानवेगोद्ग्रथितात्मबन्धनस्तद्धामलेभे चिरतः सताङ्गतिम्। एतद्ब्रह्मण्यदेवस्य श्रुत्वा ब्रह्मण्यतान्नरः। लब्धभावो भगवति कर्मबन्धाद्विमुच्यते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पृथुकोपाख्यानन्नामैकाशीतितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।